पुरा भारतदेशे गुरुकुलेषु काः काः विद्याः पठन्ति स्म। सकललिपिज्ञानं, निखिलदेशीयभाषापाण्डित्यं, षडङ्गसहितवेदसमुदायकोविदत्वं, काव्यनाटकाख्यानकाख्यायिकेतिहासचित्रकथासहितपुराणगणनैपुण्यं, धर्मशब्दज्योतिस्तर्कमीमांसादिसमस्तशास्त्रनिकरचातुर्यं, कौटिल्यकामन्दकीयादिनीतिपटलकौशलं, वीणाद्यशेषवाद्यदाक्ष्यं, सङ्गीतसाहित्यमनोहारित्वं, मणिमन्त्रौषधादिमायाप्रपञ्चचुञ्चुत्वं, मातङ्गतुरङ्गादिवाहनारोहणपाटवं, विविधायुधप्रयोगचणत्वं, चौर्यदुरोदरादिकपटकलाप्रौढत्वं च तत्तत् आचार्येभ्यः सम्यक् लब्ध्वा यौवनेन विलसन्तं कृत्येषु अनलसन्तं कुमारनिकरं निरीक्ष्य महीवल्लभः सः राजहंसः अहं शत्रुजनदुर्लभः इति परमानन्दममन्दमविन्दत इति दशकुमारचरिते दण्डिमहाकविना प्रथमोच्छ्वासे उक्तमासीत्।